दधो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य दृष्टुमज्ञागतो रणम् उपागम्य ब्रवीद्रान्द्रम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शूणिगुण्यं सनातनम् येन सर्वान् एवत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयान्महान् जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यान्तं देवासुरनमस्कृतं पूज्यस्वा विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मोहेशः तेजस्वी रश्मिपावनः येष देवासुरगणना लोकान् पथिकः स्पतिः येष ब्रह्मा च विष्णु च शिवस्कन्द प्रजापतिः महेन्द्रो दयनकालो यमहो समोऽध्यात्पतिः पितरं वससाद्या आयुः मरुतो मनुः यायुर्विह प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगा पुष्पागहस्तिमान् सुवर्णऋषं वनुर्दिवाकरः हरिवस्त्रसहस्राचि सप्त सप्ते मरीचिमान् तिमिनो मन्थन सम्पुस्तस्ता प्रान्ताण्डा अंशुमान् हिरण्यगर्भ शिशिर स्तपनो भास्करो रवि अग्निगर्भो द्विजे पुत्रः शङ्ख शिशिरनाशनः यमोस्तमो तमो वेदी ऋग्यजुष्मात् प्रभाकरः गणविष्णु प्रीतां मित्रो विन्द्यविघ्नगणात्मः अटपी मण्डली मृत्युपिङ्गल सर्वतापनः कविर्विश्वो महातेजा रक्त सर्वो भवदतः नक्षत्रताराणाम् अहितो विश्वभावनः तेजस्वामपि तेजस्वी दावदानमस्तु ते नमः पूर्वाय गिरिये पश्चिमायादये नमः ज्योतिर्गणानां पतये दीनाय तरे नमः जयाय जयभद्राय हर्षाय नमो नमः नमो नमः श्रवं श्रांश्रो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्माय प्रदाय प्रान्ताण्डाय नमो नमः ब्रह्मेशाय जितेशाय सूर्याय दीप्तवर्चसे भाससे सर्वपक्षाय रुद्राय विपुषे नमः
वाप्नाय हिम्नाय शत्रुघ्नात्मने कीर्तादिघ्नात्मदेवाय ज्योतिषराम्पतये नमः। तप्तचामी कराभाय वहने विश्वकर्मणे नमस्तमो विघ्नाय देवाय निश्चयेश भूतं प्रजा प्रभुः बलिस्तस्तपश्चैष वर्षशेष गृहस्पतिः येष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एव वेदां तृतीयुतं च फलं चैतात्मिकोऽग्निमान् वेदिश्च कर्तश्चैव करोतूनां फलं मे यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः यानि मप्तनुतिष्येषु कान्तारेषु वयेषु च कीर्तयन् पुरुषक्षन् काशीराघवः। पूज्यव्यस्वात्मेकाग्रो देवदेवं जपत्पतिम् एतत्तिदत्ता युधेषु विजयस्यसि अस्मि खने महाबाहो रावणं त्वं वैदेष्यसि एकमुक्ता तदागस्यो प्रज्ञाचार्यतात्मतम् एतद्भूत्वा महातेजा नक्षशोतो भवदतः धरं दाशात् सुप्रीतो राघवा प्रज्ञात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहंसात्मवात्मवान् तिरिञ्चन्या शुचिर्भूत धनुराधाय वीर्यवान् सर्वयत्नात्महता वते तस्य दृष्टोऽधवत् अथ रविरवनरीक्ष्य मुदितमनाः परमं परीक्ष्यमाण निशिरपति शयक्ष्यं विदित्वा सुरगणा मध्यगतो वचस्परे